আজ শ্রাবণ মাসের প্রথম বুধবার। বন্ধু, আপনারা সকলেই জানেন বুধবার দিনটি ভগবান গণেশকে সমর্পণ করা হয়েছে, যিনি হলেন সমস্ত বাধা অপসারণকারী, দারিদ্র দহনকারী, বুদ্ধি, জ্ঞান ও সমৃদ্ধির দেবতা। হিন্দু ধর্মে এই শ্রাবণ মাসটির গুরুত্ব কিন্তু অনেক। তার উপর আজ হলো গণেশ আরাধনার দিন। তাই আজ আমরা সেই সব বন্ধুদের জন্য পাঠ করছি ঋণমোচক গণেশ স্তোত্রটি। যেসব বন্ধুরা দীর্ঘদিন ধরে ঋণ কষ্টে জড়িয়ে আছেন বা যারা ঋণের কারণেই ভয়ঙ্কর অর্থকষ্টে ভুগছেন কিংবা ভয়ঙ্কর দারিদ্রতার সম্মুখীন হচ্ছেন, কিংবা যারা ব্যবসায় ক্ষতির সম্মুখীন হচ্ছেন বা ভালো কর্মসংস্থানের আশা করছেন, তার জন্য আপনাদের বিশেষ কিছুই করতে হবে না। শুধুমাত্র আমাদের এই ভিডিওতে দেওয়া ঋণমোচক গণেশ স্তোত্রটি শ্রদ্ধার সাথে দিনে অথবা রাতে যে কোনো সময় মাত্র 5 বার ভক্তি ভরে শ্রবণ করুন। দেখবেন এই স্তোত্রটি আপনার জীবনে ইতিবাচক শক্তি এনে দেবে। আপনার অর্থনৈতিক বাধা, ঋণ সব দূর হয়ে অর্থকষ্ট থেকে মুক্তি পাবেন আপনি। সেই সঙ্গে আপনার জীবনে আসবে সৌভাগ্য, সফলতা ও সমৃদ্ধি। তাহলে বন্ধু, আর কথা না বাড়িয়ে আমরা এবার পাঠ করছি ঋণমোচক গণেশ স্তোত্রটি। আপনারা ভক্তি ভরে শ্রবণ করুন। স্মরামি দেব দেবেশं বক্রতুণ্ডं মহাবলম শরশরं কৃপাসিন্ধুं নমামি ঋণমুক্তয়ে। एकक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेव द्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्तंबरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीतंबरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्रावरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं ऋणहरं स्तोत्रं सन्ध्यायां यः पठेन्नर सन्मासयं भवतारेणैव ऋणमुक्तो भविष्यति। इति ऋणविमोचन महागणपतिस्तोत्रं सम्पूर्णम्। स्मरामि देव देवेशं वक्रतुण्डं महाबलं शरशरं कृपासिन्धुं नमामि ऋणमुक्तये। एकक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेव द्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्तंबरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीतंबरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्रावरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं ऋणहरं स्तोत्रं सन्ध्यायां यः पठेन्नर सन्मासयं भवतारेणैव ऋणमुक्तो भविष्यति। इति ऋणविमोचन महागणपतिस्तोत्रं सम्पूर्णम्। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं। शरशरं कृपासिन्धुं नमामि ऋणमुक्तये। एकक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेव द्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्तंबरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीतंबरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्रावरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं ऋणहरं स्तोत्रं सन्ध्यायां यः पठन्नर सन्मासयं भवतारेणैव ऋणमुक्तो भविष्यति। इति ऋणविमोचन महागणपतिस्तोत्रं सम्पूर्णम्। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं शरशरं कृपासिन्धुं नमामि ऋणमुक्तये। एकक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेव द्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्तंबरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीतंबरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्रावरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं ऋणहरं स्तोत्रं सन्ध्यायां यः पठन्नर सन्मासयं भवतारेणैव ऋणमुक्तो भविष्यति। इति ऋणविमोचन महागणपतिस्तोत्रं सम्पूर्णम्। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं शरशरं कृपासिन्धुं नमामि ऋणमुक्तये। एकक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेव द्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्तंबरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीतंबरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्रावरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं ऋणहरं स्तोत्रं सन्ध्यायां यः पठन्नर सन्मासयं भवतारेणैव ऋणमुक्तो भविष्यति। इति ऋणविमोचन महागणपतिस्तोत्रं सम्पूर्णम्।